श्री हनुमत कवचम गंधमादन शैलस्य पुण्यस्योपरि संस्थितां सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वाल्खिल्यादयो देवा सदेवौघामहर्षयः आभ्यागम्य वसिष्ठां तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमुचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नान् महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्री हनुमान देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः मर्कटरादिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दंष्ट्रायुधेति अस्त्रं प्राच्यां वज्रतनुः पातु आग्नेयामग्निनाजितः यां यां पात्वजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ईशान्यामीयसं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मजः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विपकर्णस्यास्तथा क्षिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजेत् चतुर्वक्त्रहरुवक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलियधारकः नखान्नखायुधः पातु कङ्कणी भञ्जतस्तनौ वक्षः पात्वस्वमवक्षघ्नुः
महूदरहरुदरां केसरी नन्दनो मध्यां पातु पूर्वां प्रयत्नतः नाभिं पातु सदा पद्मा नाभस्य निजशक्तिमान् पृष्ठां पातु रणे पृष्ठां नादेयः सर्वदा हितः गुदां रक्तगुदः पातु गुह्यां गुह्यस्त्वलिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनि पातु हितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर श्रीसङ्कटमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधरद्भुतवैभवश्री दीनार्तिदावदहनो वरदो वरेण्यः सङ्कटमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषः श्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवा प्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनां स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतः श्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवः श्रीः प्राकम्पनिर्विभुरुदन् चतुर्भूतैनः सीतार्तिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वारणेश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपतोऽधिदेशाम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षणो गणः संवर्तोद्धतवारिददोद्धतरवः प्रयुच्चे गदा विभ्रमः
श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो बिभद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कटमोचनविभुस्तवं नराणां दारिद्र्यदुःखदहनं समनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोहरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रम् एव तदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कटमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणेऽर्पितम् श्रीहनुमत्कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितां सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वाल्खिल्यादयो देवा सदेवौघामहर्षयः आभ्यागम्य वसिष्ठां तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमुचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेश यां ब्रूहि परमर्षयः एतत् प्रश्नान्महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटरादिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दंष्ट्रायुधेति अस्त्रं प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाघ्नो गमनः सर्वदा महान् ईशान्यामीयसं पातु
पातु यत्नेन नान्यथा। ऊर्ध्वमूर्धात्मजः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय। ह्रूं ह्रूं फट् स्वाहा। त्रिशूलघ्नः शिरः पातु भालं भालीक्षणः प्रभुः। कर्णोपात्विपकर्णस्यास्तथा क्षिण्यक्षसंहरः। हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजीत्। चतुर्वक्त्रहरुवक्त्रं पातु दन्तानि सर्वदा। शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धो मे सन्धिकारकः। अङ्गुलिः पातु रामस्य वर्णाङ्गुलिधारकः। नखान्नखायुधः पातु कङ्कणी भञ्जतस्तनौ। वक्षः पात्वस्वमवक्षघ्नुः महूदरहरुदरं। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यां गुह्यस्त्वलिङ्गकः। उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः। स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो। स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो। दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पातु हितावध्यः रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्धानकारण्यां रामायानि यदत्तवान्। संग्रामे तु महामोहान् सर्वदा सर्वतो जया। जलेग्रहहरः पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर। श्रीसङ्कटमोचनस्तोत्रम्। सिन्दूरपूररुचिरो बलवीर्यसिन्धुः। बुद्धिप्रभावनिधरद्भुतवैभवश्री। दीनार्तिदावदहनो वरदो वरेण्यः। सङ्कटमोचनविभुस्तनुतां शुभं नः। सोत्साहलङ्घितमहार्णवपौरुषः श्रीः। लङ्कापुरी प्रदहनप्रथितप्रभावः। घोराहवा प्रमथितारिचयप्रवीरः। प्राभञ्जनिर्जयति मर्कटसार्वभौमः। द्रोणाचलानयनवर्णितभव्यभूतिः। श्रीरामलक्ष्मणसहायकचक्रवर्ती। काशीस्थदक्षिणविराजितसौधमल्लः। श्रीमारुतिर्विजयते भगवान् महेशः। नूनां स्मृतोऽपि ददते भजतां कपीन्द्रः। सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं। सम्मोदकप्रिय उपैति परं प्रहर्षं। रामायणश्रवणतः पठतां शरण्यः।
श्रीभारतप्रवरयुद्धरथोद्धतः श्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगु मुष्टिप्रहारपरमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवः श्रीः प्राकम्पनिर्विभुरुदन् चतुर्भुतैनः सीतार्तिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वारणेश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपतोऽधिदेशाम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पृष्टरक्षणोगणः संवर्तोद्धतवारिददोद्धतरवः प्रयुच्चे गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो बिभद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हरणं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कटमोचनविभुस्तवं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोहरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रम् एव तदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कटमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितम् श्रीहनुमत्कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वाल्खिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठां तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमुचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमैवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेश यां ब्रूहि परमर्षयः एतत् प्रश्नान् महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः
शृणुध्वं हि यथा पूर्वं सुविस्तरात्। वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटरादिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दंष्ट्रायुधेति अस्त्रं प्राच्यां वज्रतनुः पातु आग्नेयामग्निनाजितः यां यां पात्वजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाघ्नो गमनः सर्वदा महान् ईशान्यामीयसं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मजः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशृघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विपकर्णस्यास्तथा क्षिण्यक्षसंहरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजेत् चतुर्वक्त्रहरुवक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलियधारकः नखान्नखायुधः पातु कङ्कणी भञ्जतस्तनौ वक्षः पात्वस्वमवक्षघ्नुः महोदरहरुदरं केसरी नन्दनो मध्यं पातु पूर्वां प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यां गुह्यस्त्वलिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनिपात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर श्रीसङ्कटमोचनस्तोत्रम्
सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधरद्भुतवैभवश्री दीनार्तिदावदहनो वरदो वरेण्यः सङ्कटमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषः श्रीः लङ्कापुरीप्रदहनप्रथितप्रभावः घोराहवाप्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनां स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतः श्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदञ्चतुर्भूतैनः सीतार्तिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वारणेश्वरः सभिधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपतोऽधिदेशाम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पृष्टरक्षणो गणः संवर्तोद्धतवारिददोद्धतरवः प्रयुच्चे गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो बिभद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कटमोचनविभुस्तवं नराणां दारिद्र्यदुःखदहनं समनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोहरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रम् एव तदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कटमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं श्रीहनुमत्कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितां सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वाल्खिल्यादयो देवा सदेवौघा महर्षयः आभ्यागम्य वसिष्ठां तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमुचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं
त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेश यां ब्रूहि परमर्षयः एतत् प्रश्नान्महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटरादिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दंष्ट्रायुधेति अस्त्रं प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाघ्नो गमनः सर्वदा महान् ईशान्यामीयसं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मजः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विपकर्णस्यास्तथा क्षिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजेत् चतुर्वक्त्रहरुवक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धो मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलियधारकः नखान्नखायुधः पातु कङ्कणी भञ्जतस्तनौ वक्षः पात्वस्वमवक्षघ्नुः महूदरहरुदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यां गुह्यस्त्वलिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो
दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनिपात्वहितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर श्रीसङ्कटमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधरद्भुतवैभवश्री दीनार्तिदावदहनो वरदो वरेण्यः सङ्कटमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषः श्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवा प्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनां स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतः श्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदन् चतुर्भूतैनः सीतार्तिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वारणेश्वरः सभिधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपतोऽधिदेशाम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पृष्टरक्षणो संवर्तोद्धतवारिददोद्धतरवः प्रयुच्चे गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो बिभद्भञ्जनः रक्षः पिशाच भयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कटमोचनविभुस्तवं नराणां दारिद्र्यदुःखदहनं समनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोहरथाप्तिं
श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रम् एव तदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसाद सुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः संकटमोचनस्तोत्रम् शंकराचार्यभिक्षुणा महेश्वरेण रचितां मारुतेश्चरणैर्पितां श्रीहनुमत्कवचम् गन्धमादनशैलस्य पुण्यस्योपरि संस्थितां सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वाल्खिल्यादयो देवा सदेवोघामहर्षयः आभ्यागम्य वसिष्ठां तां नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमुचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमैवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेश यां ब्रूहि परमर्षयः एतत् प्रश्नान् महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटरादिकीलकं वज्रकायेति कवचं बलवानिति योनिः दंष्ट्रायुधेति अस्त्रं प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाघ्नो गमनः सर्वदा महान् ईशान्यामीयसं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मजः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विपकर्णस्यास्तथा क्षिण्यक्षसंहरः हनुमान् मे हनुः पातु
नासिकाङ्घ्रमनासिजीत् चतुर्वक्त्रहरुवक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलियधारकः नखान्नखायुधः पातु कङ्कणी भञ्जतस्तनौ वक्षः पात्वस्वमवक्षघ्नुः महूदरहरुदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यां गुह्यस्त्वलिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनि पातु हितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानी यदत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जया जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह श्रीसङ्कटमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधरद्भुतवैभवश्री दीनार्तिदावदहनो वरदो वरेण्यः सङ्कटमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषः श्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवा प्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनां स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षं रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतः श्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवश्रीः प्राकम्पनिर्विभुरुदं चतुर्भूतैनः
सीतार्तिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वारणेश्वरः सभिधिशिक्षितकालनेमिः पञ्चाननूपनयतां विपतोऽधिदेशाम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पृष्टरक्षणोगणः संवर्तोद्धतवारिददोद्धतरवः प्रयुच्चे गदाभिभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो बिभद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हरणं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कटमोचनविभुस्तवं नराणां दारिद्र्यदुःखदहनं समनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोहरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रम् एव तदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कटमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितं श्रीहनुमत्कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितां सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वाल्खिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठां तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमुचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतेकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेश यां ब्रूहि परमर्षयः एतत् प्रश्नान्महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्तरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटरादिति कीलकं वज्रकायेति कवचं
बलवानिति योनिः दंष्ट्रायुधीति अस्त्रां प्राच्यां वज्रतनुः पातु आग्नेयामग्निनाजितः यां यां पात्वजनी पुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यघ्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाघ्नो गमनः सर्वदा महान् ईशान्यामीयसं पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मजः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विपकर्णस्यास्तथा क्षिण्यक्षसंहरः हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजेत् चतुर्वक्त्रहरु वक्त्रं पातु दन्तानि सर्वदा शूलदंष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलियधारकः नखान्नखायुधः पातु कङ्कणी भञ्जतस्तनौ वक्षः पात्वस्वमवक्षघ्नुः महूदरहरुदरां केसरी नन्दनो मध्यं पातु पूर्वां प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यां गुह्यस्त्वलिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयो दैत्यानां शीर्षविन्यस्त पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनि पातु हितावध्यः रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामिह मुनीश्वर श्रीसङ्कटमोचनस्तोत्रम् सिन्दूरपूररुचिरो बलवीर्यसिन्धुः बुद्धिप्रभावनिधरद्भुतवैभवश्री दीनार्तिदावदहनो वरदो वरेण्यः सङ्कटमोचनविभुस्तनुतां शुभं नः सोत्साहलङ्घितमहार्णवपौरुषः श्रीः लङ्कापुरी प्रदहनप्रथितप्रभावः घोराहवा प्रमथितारिचयप्रवीरः प्राभञ्जनिर्जयति मर्कटसार्वभौमः
द्रोणाचलानयनवर्णितभव्यभूतिः श्रीरामलक्ष्मणसहायकचक्रवर्ती काशीस्थदक्षिणविराजितसौधमल्लः श्रीमारुतिर्विजयते भगवान् महेशः नूनां स्मृतोऽपि ददते भजतां कपीन्द्रः सम्पूजितो दिशति वाञ्छितसिद्धिवृद्धिं सम्मोदकप्रिय उपैति परं प्रहर्षम् रामायणश्रवणतः पठतां शरण्यः श्रीभारतप्रवरयुद्धरथोद्धतः श्रीः पार्थैककेतनकरालविशालमूर्तिः उच्चैर्घनाघनघटविकटाट्टहासः श्रीकृष्णपक्षभरणः शरणं ममास्तु जङ्घालजङ्घ उपमातिविदूरवेगो मुष्टिप्रहारपरमूर्च्छितराक्षसेन्द्रः श्रीरामकीर्तितपराक्रमणोद्धवः श्रीः प्राकम्पनिर्विभुरुदन् चतुर्भुतैनः सीतार्तिदारुणपटुः प्रबलः प्रतापी श्रीराघवेन्द्रपरिरम्भवरप्रसादः वारणेश्वरः सविधिशिक्षितकालनेमिः पञ्चाननोपनयतां विपतोऽधिदेशाम् उद्यद्भानुसहस्रसन्निभतनुः पीताम्बरालङ्कृतः प्रोज्ज्वालानलदीप्यमाननयनो निष्पिष्टरक्षणो गणः संवर्तोद्धतवारिददोद्धतरवः प्रयुच्चे गदाविभ्रमः श्रीमान् मारुतनन्दनः प्रतिदिनं ध्येयो बिभद्भञ्जनः रक्षः पिशाचभयनाशनमामयाधि प्रोच्चैर्ज्वरापहरणं हननं रिपूणां सम्पत्तिपुत्रकरणं विजयप्रदानं सङ्कटमोचनविभुस्तवं नराणां दारिद्र्यदुःखदहनं शमनं विवादे कल्याणसाधनमङ्गलवारणाय दाम्पत्यदीर्घसुखसर्वमनोहरथाप्तिं श्रीमारुतेस्तव शतावृत्तिरातनोति स्तोत्रम् एव तदनुवासरमाप्तकामः श्रीमारुतिं समनुचिन्त्य पठेत् सुधीरः तस्मै प्रसादसुमुखो वरवानरेन्द्रः साक्षात्कृतो भवति शाश्वतिकः सहायः सङ्कटमोचनस्तोत्रं शङ्कराचार्यभिक्षुणा महेश्वरेण रचितं मारुतेश्चरणैर्पितम्।